सहस्रं च ब्रूहि गार्ग्य महामते। महालक्ष्म्या महादेव्या भुक्तिमुक्त्यर्थसिद्धये। गार्ग्य उवाच। सनत्कुमारमासीनं द्वादशादित्यसन्निभम्। अपृच्छन्योगिनो भक्त्या योगिनामर्थसिद्धये। सर्वलौकिककर्मभ्यो विमुक्तानां हिताय वै। भुक्तिमुक्तिप्रदं जप्यम् अनुब्रूहि दयानिधे। सनत्कुमार भगवन् सर्वज्ञोऽसि विशेषतः। आस्तिक्यसिद्धये नृणां क्षिप्रधर्मार्थसाधनम्। खिद्यन्ति मानवाः सर्वे धनाभावेन केवलम्। सिद्ध्यन्ति धनिनोऽन्यस्य नैव धर्मार्थकामनाः। दारिद्र्यध्वंसिनी नाम केन विद्या प्रकीर्तिता। केन वा ब्रह्मविद्यापि केन मृत्युविनाशिनी। सर्वा सांसारभूतैका विद्यानां केन कीर्तिता। प्रत्यक्षसिद्धिदा ब्रह्मन्तामाचक्ष्वदयानिधे। सनत्कुमार उवाच। साधु पृष्टं महाभागाः सर्वलोकहितैषिणः। महतामेष धर्मश्च नान्येषामिति मे मतिः। ब्रह्म विष्णु महादेव महेन्द्रादि महात्मभिः। सम्प्रोक्तं कथयाम्यद्य लक्ष्मीनामसहस्रकम्। यस्योच्चारणमात्रेण दारिद्र्यं।